हरि ओम श्री कृष्ण कमलानाथो वासुदेवसनातनः वसुदेवात्मज पुण्यो लीलामानुष विग्रहः श्रीवत्स कौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासि गदाशङ्खाद्युदायुधः देवकी नन्दनश्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटो नघः नवनीतनवाहारो मुचुकुन्दप्रसादकृत् षोडशस्त्रीसहस्रेशस्त्रिभङ्गी मधुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो योगिनां पतिः वत्सपादहरोऽनन्तो धेनुकासुरभञ्जनः त्रिणीकृततृणावर्तो यमणार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामणाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यसमप्रभः इळापतिः परं ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाले पीतवासाः पारिजातापहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः कामजनकः कञ्जलोचनः मधुका मथुरानाथो द्वारकानायको बली वृन्दावनान्तः सञ्चारी तुलसीदामभूषणः स्यमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा गन्धानुलिप्ताङ्गो मायी परमपूरुषः मुष्टिकासुरचाणूरमल्लयुद्धविशारदः संसारवैरी कंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरच्छेत्ता दुर्योधनकुलान्तकः विदुराक्रोरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुः भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहोदधिः काळीयफणमाणिक्यरञ्जितः श्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः नारायणः परं ब्रह्मवन्नगाशनवाहनः जलक्रीडासमासक्तगोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्यो दयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं कृष्णस्य देवस्य नाम्नामष्टोत्तरं शतम् कृष्णेन कृष्णभक्तानां गीतं गीतामृतं पुरा स्तोत्रं कृष्णप्रियतमं श्रुतं तस्मान्मया परम् कृष्णनामामृतं नाम
परमानंद कारणम् इति बाधादि दुःखघ्नम् परमायुष्यवर्धनम् दानम् व्रतम् तपस्तीर्थम् यत्कृतम् त्विह जन्मनि जपताम् शृण्वतामेतत् कोटिकोटिगुणम् भवेत् पुत्रप्रदमपुत्राणाम् अगतीनाम् गतिप्रदम् धनावहम् दरिद्राणाम् जयेच्छूनाम् जयावहम् शिशूनाम् गोकुलानाम् च पुष्टिदम् पूर्णपुण्यदम् बालरोगग्रहादीनाम् शमनम् शान्तिमुक्तिदम् समस्तकामदम् सद्यः कोटिजन्माघनाशनम् अन्ते कृष्णस्मरणदम् भवता पत्रयापहम् कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने इमम् मन्त्रम् जपन् देवि व्रजम् तिष्ठन् दिवानिशि सर्वग्रहानुग्रहभाक् सर्वप्रियतमो नरः पुत्रपौत्रैः परिवृतः सर्वसिद्धिसमृद्धिमान् निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात् इति श्रीनारद पञ्चरात्रे ज्ञानामृतसारे उमामहेश्वर संवादे धरणीशेष संवादे श्रीकृष्णाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्।